हे स्वामिनाथ करुणाकर दीनबन्धो श्रीपार्वतीशमुखपङ्कजपद्मबन्धो श्रीशादिदेवगणपूजितपादपद्मा वल्ली सनातमम करावलम्बम् देवादिदेवसुतदेवगणाधिनाथ देवेन्द्रवञ्जभृतुपङ्कजमञ्जुपाद देवर्षि नारद मुनीन्द्र सुगीतकीर्ते देहि करावलम्बम् नित्यान्नदाननिरता तस्मात् प्रधान परिपूरितभक्तकामां श्रुत्यागमप्रणववाच नि च वल्ली सनातमम देहि करावलम्बम् क्रौञ्चा सुरेन्द्रपरिकण्डनशक्तिशूला पाशादिशस्त्रपरिमण्डितदिव्यपानी श्रीकुण्डलीशदृततुण्डशिकीन्द्रवाहा पल्ली सनातमम देहि करावलम्बं देवादिदेवरतमण्डलमत्यवेत्या देवेन्द्रपीठनगरं दृढचापहस्तं शूरं निहत्य सुरकोटिभिरीच्यमाना वल्ली सनात मम देहि करावलम्बं हारादिरत्नमनियुक्तकिरीटहार केयूरकुण्डलसत्कवचाभिराम हे वीरतारक जयामर वल्ली सनात देहि करावलम्बम् पञ्चाक्षरादिमनुमन्त्रितगाङ्गतोयैः पञ्चामृतैः प्रमुदितेन्द्रमुखैर्मुनीन्द्रैः पट्टाभिषिक्तहरियुक्तपरा सनाता वल्ली सनातमम देहि करावलम्बम् श्री कार्तिकेयकरुणामृतपूर्णदृष्ट्या कामादिरोगकलुषीकृतदुष्टचित्तं भक्त्वा तु मामवकलादरकान्ति वल्ली देहि करावलम्बं सुब्रह्मण्यकरावलम्बं पुण्यं ये पठन्ति ते सर्वे मुक्तिमायान्ति सुब्रह्मण्यप्रसादतः सुब्रह्मण्यकरावलम्बमिदं प्रातरुत्ताय यः पठेत् कोटिजन्म पापं तत्क्षणादेव नश्यति